नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिदा नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्येत्यभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संचिता नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संचिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शोधारूपेण संचिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संचिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संचिता नमस्तस्यै